శ్రీ గణేశాయ నమః, శ్రీ సరస్వత్యై నమః, శ్రీ గురుభ్యో నమః. నాన్న, నీ పేరేంటి? సాంఘిక వ్యాయామం. శాన్విక. అమ్మ పేరు? సుష్మిత. సుష్మిత. నాన్నగారి పేరు? వినాయక్. వినాయక్. నువ్వు ఏ స్కూల్లో చదువుతున్నావు? ఏ క్లాస్ చదువుతున్నావు? విజ్ఞాన్ స్కూల్ 4th క్లాస్. వెరీ గుడ్. అండ్ నీ భగవద్గీత టీచర్ ఎవరు? సీతా బసవరాజ్ మ్యామ్. వెరీ గుడ్. సో ఇప్పుడు మనము సెకండ్ మాడ్యూల్ టెస్ట్ తీసుకుంటున్నాం, చాప్టర్స్ 1, 14 and 17. ఓకే, స్టార్ట్ చేద్దామా? ఓకే మ్యామ్. धृष्टकेतुश्चेकितानः దుష్టకేతుశ్చేకితానః కాశీరాజశ్చ వీర్యవాన్ పురుజిత్ కుంతిభోజశ్చ శీఘ్రశ్చ నరపుంగవః యుధామన్యుశ్చ విక్రాంతः ఉత్తమౌజాశ్చ వీర్యవాన్ సౌభద్రశ్చ మహాబాహుః శంఖాన్ దద్ము. నిమిషం మళ్ళీ చెప్పు. యుధామన్యుశ్చ యుధామన్యుశ్చ విక్రాంతः ఉత్తమౌజాశ్చ వీర్యవాన్ సౌభద్రశ్చ మహాబాహుః सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदस्तिस्तथैव च अन्ये च बहवश्चूराः मदर्थे त्यक्त्वा जीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं. ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यम् इदमाह महीपते दृष्टद्युम्नो विराटश्च. कादु. ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यमिदमाह महीपते. अर्जुन उवाच सेनयोरुभयोर्मध्ये तं स्थापयामेच्युत यावदेतान्निरीक्ष्यहं योद्धुकामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् जनसमुद्यमे योत्स्यमानान् वेक्षेऽहं य एते समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धेऽपि चिकीर्षवः. सञ्जय उवाच एवमुक्त्वा ऋषिकेशः गुडाकेशेन मुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यतां समवेतान् कुरुनिति. यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत. यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रस्य दुर्बुद्धेः. మళ్ళీ చెప్పు. యది మామప్రతీకారం శస్త్రం శస్త్రపాణయः ధార్తరాష్ట్రాన్ హన్యుః తన్మే క్షేమతరం భవేత్. సంజయ ఉవాచ ఏవముక్త్వార్జునः సంఖ్యే రథోపస్థ ఉపావిశత. విసృజ్య సశలోభేన శోకసంవిగ్న మానసః. విసృజ్య సశరం చాపం శోకసంవిగ్న మానసః. ఈ మొత్తం శ్లోకం మళ్ళీ చెప్పు. సంజయ్ ఉవాచ నుంచి
संजय उवाच టెన్షన్ లేదు, కూల్ గా ఉండు. ఏవముక్త్వార్జున సంఖ్యే एवमुक्त्वार्जुनः सङ्ख्ये यथोपस्थ उपाविशत् विसृज्य सशरोभेन शोकसंविघ्नमान् मानसः విసృజ్య సశరం చాపం विसृज्य सशरं चापं शोकसंदिग्न मानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ఓకే. సర్వయోనిషు కౌంతేయ सर्वयोनिषु कौन्तेय मूढयः सम्भवन्ति याः तासां ब्रह्ममहद्योनियां बीजप्रतः पिता सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनं प्रमादालस्य निद्राभिः तन्निबध्नाति भारत చాలు. सत्तं అప్రకాశో ప్రవృత్తిశ్చ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहवृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु परं दुःखम् अज्ञानं तमसः फलम् ज्ञानेतानतीत्यत्रीन् गुणानेतानतीत्रैत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गेऽस्मिन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चेतान् त्रीन् गुणानति वर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च भारत पाण्डव प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणा वर्तन्ते इत्येव यो वदिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रियाप्यो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोः కరెక్టే. मानापमानयोः तुल्यो मित्रादिपक्षयोः सर्वारंभ परित्यागी गुणातीतः स उच्यते मां च योगविचारिण्या भक्तियोगेन सेवते स गुणान् समतीत्यैत्रान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। अथ सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः। अर्जुन उवाच शास्त्रविधिमुत्सृज्य यजन्ते तामसा जनाः यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच विविधा भवति श्रद्धा देहिनां सा स्वभाव च सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं तपसः यो यच्छ्रद्धः स एव सः
यजन् श्रद्धामयोऽयं पुरुषः श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धस् यो यच्छ्रद्ध यो यो यच्छ्रद् यच्छ्रद्धः स यो यच्छ्रद्धः स एव सः। एव सः यजन्ते हाँ, सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणां श्रान्ये युजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासिन निश्चयान् विधिहीनमसृष्टान्नम् विधिहीनमसृष्टानं मन्त्रहीनमदक्षिणं श्रद्धाविरतं यज्ञं तामसं परिचक्षते सत्कारमानपु కాదు. विधिहीनमसृष्टानं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देव ఉమ్, देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवं ब्रह्मचैकमहिंसा च शारीरं तपोज्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते అనుద్వేగకరం వాక్యం చెప్పు మళ్ళా. अनुद्वेगकरं वाक्यं सत्यं प्रीतं चेत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते ఉమ్, श्रद्धया परया तप्तं तपस्तप्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिशिक्ष्यते ఆదేశకాలే सत्कारमान యద్దానం आदेशकाले यद्दानं पात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतं सन् तत्तामसमुदाहृतं तात तात ఓం ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधस्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानन्तपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनपि सन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मेण तथा सच्चब्दः पार्थे युज्यते यज्ञे तप्यसिद्धाने च स्थितिस्थितिचोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धयाहुतं दत्तं तपस्तप्त्रिविधं नरैः तपस्तप् మళ్ళీ చెప్పు. అశ్రద్ధయ तपस्तप्तं चेत् अश्रद्धयाहुतं दत्तं तपस्तप्तं कृतं चेत् असदित्युच्यते पार्थ अनुचितत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। కొద్దిగా పాసెస్ వచ్చాయి నాన్న, ఇంకొంచెం ప్రాక్టీస్ ఉంటే బాగుంటుంది. రెండు చోట్ల అక్కర్లేని చోట్ల దీర్ఘాలు పెట్టావు, రెండు చోట్ల కావలసిన చోట ఒక చోట పెట్టలేదు. ఒక నిమిషం. బట్ బాగుంది, ప్రొనౌన్సియేషన్ బాగుంది. కొద్దిగా నువ్వు టెన్షన్ పడకుండా ఉంటే బాగా చెప్తావు. నువ్వు టెన్షన్ పడడం వల్ల ఆగిపోతుంది. నీకు వచ్చు, కాకపోతే నువ్వు అక్కడ కొంచెం టెన్షన్ పడడం వల్ల ఆగుతోంది. ఈ టెన్షన్ పడకు, సరేనా? టెన్షన్ ఏం వద్దు. ఇక్కడ నిబధ్నంతి సత్వం రజస్తమ ఇతి గుణాః ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహీనమవ్యయం అని చెప్పావు. అక్కడ దీర్ఘం లేదు, దేహీనమవ్యయం అంతే. ఓకే, అట్లా ఇది ఒకటి చూసుకో. అదర్వైజ్ బాగానే ఉందంతా. ఓకే, టెన్షన్ పడద్దు. ఓకే, నీకు అన్నీ వచ్చు. ఓకే అయితే ఓకే నాన్న, ఒక్క నిమిషం.